नारसिंहाय नमः ॐ लक्ष्मीनारसिंहाय नमः ॐ लक्ष्मी नारसिंहायदवः नि्नि व्यासा व्यासूपा वैष्णव नमो वै ब्रम्ह निधा नमो नम अवसारा शुद्धा

श्रीराम राम मनोरमे ी सहस्रत्तुल्यं श्रीराम श्रीराम रामेति रमे रामे सहस्रनाम तत्तुल्यं श्रीरामनामवरालनि श्रीराम राम रामेति रमे रामे मनोरमी सहस्रनाम तत्तुल्यं श्रीरामनामवरालने ॐ हिरण्य

ॐ नमो नारायणाय ॐ नमः शिवाय ॐ श्रीमात्री नमः ॐ श्री दामोदराय नमः ॐ श्रीधात्र्यै नमः ॐ श्रकृय नमः श्री

स्वर्णकुण्डलशोभितं सरोजशोभितोरस्कं रत्नकेयूरशोभितं तप्तकाञ्चनसङ्काशं पीतनिर्मलवाससम् इन्द्रादिसुरमौलिस्थस्फुरन्माणिक्यदीप्तिभिः विराजितपदद्वन्द्वं शङ्खचक्रादिहेतिभिः गरुत्मता च विनयात् स्तूयमानं मुदान्वितं स्वहृत्कमलसंवासं कृत्वा तु कवचं पठेत् नृसिंहोमे शिरः पातु लोकरक्षार्थसम्भवः सर्वगोपिस्तम्भवासः भालं मे रक्षतु ध्वनिं नृसिंहोमे दृशौ पातु सोमसूर्याग्निलोचनः ప్రతెంమే పాతు ధృహలేర్ మునివర్గ్య స్తుతి ప్రియః తులసి కొట దగ్గర చేసుకున్న చిన్న పూజ చూడండి సస్ తు ముఖం లక్ష్మీవంతః అమ్మయ్య ధర్మ మార్గంలో నడిపి నడవాలి అని మనం మనకు ప్రసాదించాలని కోరుకుంటూ